नमो नमः। अद्य 5,126 क्रोधिनामसंवत्सरे दक्षिणायने वर्षाऋतौ आषाढमासे शुक्लपक्षे प्रतिपदायां शनिवासरे जुलै मासस्य 6 दिनाङ्के कालिदासदिवसः अस्ति। तन्निमित्तेन जगति प्रसिद्धं कविकुलगुरु कालिदासेन मन्दाक्रान्ताछन्दे विरचितं मेघदूतकाव्यं सारांशरूपेण अवगच्छामः। प्राणप्रियायाः प्रियतमायाः विरहं प्राप्तस्य एतस्य यक्षस्य भावनाप्रधानं प्रेमिकस्य विरहगीतम् एतत् मेघदूतं। तस्याः स्मृत्यां सः यक्षः मग्नः एकैकं दिनं युगवत् यापितस्य प्रियकरस्य अन्तर्व्यथा इदम्। धनपतेः कुबेरस्य सेवकः अस्ति एकः यक्षः। नवविवाहितः सः तस्य पत्नी यथा मनमोहिनी यत् स्वर्गाधिपतिरतां कामयेत् तर्हि एतस्य मनः कुत्र अन्यत्र संलग्नं भवेत्। सततं तस्याः चिन्तने मग्नासीत् सः। कोऽपि प्रमादः जातः। तेन क्रुधात् कुबेरात् यक्षः शापं प्राप्तवान्। तस्य यक्षस्य कृते तडिताघातादपि अधिकं दुःखकारकं जातम्। शापग्रस्तः यक्षः श्रीरामस्य चरणस्पर्शेन पुनीते पावने रामगिर्याश्रमे कालयापनं प्रारभत। विरहस्य परिणामस्तु एवं यत् कृशहस्तात् कङ्कणं कदा पतति तदपि सः न ज्ञातवान्। विरही सः केवलम् आशातन्तुभिः जीवितः। केवलं श्वासाः चलन्ति। आषाढस्य प्रथमे दिवसे सः रामगिर्यां वप्रक्रीडारतानां गजानाम् इव नवमेघं दृष्टवान्। ये सुखे रताः सन्ति तेषां मनः अपि मेघदर्शनेन पर्याकुलं भवति। तत्र विरहाग्निप्राप्तानां का अवस्था भवेत्। सः यक्षः अवलोकयति यत् मेघाः उत्तरदिशं गच्छति। एका अद्भुतरम्या कल्पना तस्य मनसि उद्धृता यत् एषः मेघः अलकानगरीम् अपि गमिष्यति। एषः मम प्रियतमां प्रति सन्देशस्य प्रेषणस्य मम कार्यं निश्चयेन करिष्यति। अस्मिन् विचारे मेघः निर्जीवः क्षणिकः च इति सामान्यविचाराः तस्य मनसि न आगच्छति, यतः सः विरहव्याकुलः। एतादृशः यक्षः प्रियतमां प्रति सन्देशं नयतुं तं मेघं दूतं करोति। मेघः तु मूकः एव, परं तस्य मौनम् एव सम्मतिः इति मत्वा मेघाय कुसुमार्घ्यं यक्षः अर्पयति। मधुरैः वचनैः तं मनोगतं कथयति। यक्षस्य संवादः एकाङ्गी प्रारभते। यक्षः मेघं रामगिरितः अलकानगरीपर्यन्तं मार्गं वर्णयति। मार्गे यानि सौन्दर्यस्थलानि सन्ति तेषां वर्णनमपि करोति। यक्षः तस्य मेघस्य प्रवासमार्गः कथम् अत्याधिकाकर्षकः अस्ति इति तस्य उत्सुकतानिर्माणार्थम् अपि यतते। मार्गे विलसन् निसर्गः, रम्याः गर्ताः, मनोहारी वनराजी पर्वतराजी, जीवनरेखा स्वरूपिण्यः सरितः, निबिडारण्यानि, जलप्रवाहाः इत्येतत् सर्वं मनोहरम्। नदीतीरेषु विद्यमानानि प्रेमीजनैः पूरितानि उद्यानानि नगराणि च श्रमलेशमपि न स्मारयेयुः। धनिकगृहे लावण्यलतिकाः, विभ्रमकारिण्यः गणिकाः, आत्मभानगलितप्रेमिकाः यात्राश्रमान् नाशयेयुः। मनोहराः नदीसङ्गमाः, नगाधिराजहिमालयः, सूरयुवतीनां दर्पण इव कैलासः, तत्र विराजमाना अलकानगरी इत्येतान् च सविस्तरं वर्णयति। पूर्वमेघे मार्गे स्थितानां निसर्गपरिपूर्णानां स्थलानाम्, उत्तरमेघस्य आरम्भे च अलकानगर्याः चित्रोपमं वर्णनं करोति।
सः स्वस्य गृहस्य वर्णनं भावपूर्णतया करोति। अनन्तरं सः जीवनस्वरूपायाः प्रियतमायाः वर्णनसमये देहभानम् अपि विस्मरति। अन्तिमेषु 12 श्लोकेषु यक्षस्य प्रियां प्रति सन्देशः अस्ति। स्वस्य विकलावस्थायाः वर्णनं कुर्वन् यक्षः स्वस्य अस्तित्वस्य प्रमाणं वदति। प्रियया विना व्याकुलः अहम् अचिरादेव पुनर्मिलामि इति सन्देशं प्रेषयति, येन तया तस्याः जीवनं धारणीयम्। परं तस्य सन्देशस्य प्रस्तावनारूपेण अवतीर्णाः पूर्वश्लोकाः नाम मानवीभावनानाम् अजरामरा मनोहारी माला इव। 120 श्लोकानाम् एतत् गीतकाव्यं सहस्रशः वर्षानन्तरम् अपि रसिकप्रेम्णाम् आत्मकथनम् इव भाति। मानवीयस्य अन्तःकरणस्य शाश्वतं चित्रमस्ति मेघदूतम्। धन्यवादः। यदि रोचते तर्हि अवश्यं लैक्, शेर् तथा सब्स्क्रैब् करोतु।